हरिः ओम श्री गुरुभ्यो नमः. These shlokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaaya. Sriman Narayaniyam Dashakam 31 Sloka 8 Tavat Daityaha tu Tavat Daityastu Tavat Daityastu Anumatim Rite Bhartuhu Anumatim Rite Bhartuhu Anumatim Rite Bhartuhu Anumatim Rite Bhartuhu Tavat Daityastvanumati Mrite Bhartuhu Tavat Daityastvanumati Mrite Bhartuhu Arabdha Yuddhaha Tavat Daityastvanumati Mrite Bharturarabdha Yuddha Tavat Daityastvanumati Mrite Bharturarabdha Yuddha Deva Upetai Bhavat Anucharaihi देव उपेतै भवत् अनुचरैः देवोपेतैर्भवदनुचरैः देवोपेतैर्भवदनुचरैः संगताः भङ्गम् आपन् संगताः भङ्गम् आपन् देवोपेतैर्भवदनुचरैः संगता भङ्गमापन् देवोपेतैर्भवदनुचरैः संगता भङ्गमापन् तावद् दैत्यास्त्वनुमति मृते भर्तुरारब्धयुद्धा देवोपेतैर्भवदनुचरैः संगता भङ्गमापन् तावद् दैत्यास्त्वनुमति मृते भर्तुरारब्धयुद्धा देवोपेतैर्भवदनुचरैः संगता भङ्गमापन् कालात्मा अयं वसति पुरतः कालात्मा अयं वसति पुरतः कालात्मयं वसति पुरतो कालात्मा अयं वसति पुरतो यत् वशात् प्राक् चिताः स्मः यत् वशात् प्राक् चिताः स्मः कालात्मयं वसति पुरतो यत् वशात् प्राग्जिताः स्मः कालात्मयं वसति पुरतो यत् वशात् प्राग्जिताः स्मः किं वह युद्धैः किं वह युद्धैः किं वो युद्धैः इति बलिगिरा ते अथ पातालमापुः ते अथ पातालम् आपुः किं वो युद्धैरिति बलिगिरा तेऽथ पातालमापुः किं वो युद्धैरिति बलिगिरा तेऽथ पातालमापुः कालात्मायं वसति पुरतो यद्वशात् प्राग्जिताः स्मः किं वो युद्धैरिति बलिगिरा तेऽथ पातालमापुः कालात्मायं वसति पुरतो यद्वशात् प्राग्जिताः स्मः किं वो युद्धैरिति बलिगिरा तेऽथ पातालमापुः तावद्दैत्यास्वनुमतिमृते भर्तुरारब्धयुद्धा देवोपेतैर्भवदनुचरैः संगता भङ्गमापन् कालात्मायं वसति पुरतो यद्वशात् प्राग्जिताः स्मः किं वो युद्धैरिति बलिगिरा तेऽथ पातालमापुः तावद्दैत्यास्त्वनुमतिमृते भर्तुरारब्धयुद्धा देवोपेतैर्भवदनुचरैः संगता भङ्गमापन् कालात्मयं वसति पुरतो यद्वशात् प्राग्जिताः स्मः किं वो युद्धैरिति बलिगिरा तेऽथ पातालमापुः तावद्दैत्यास्वनुमतिमृते भर्तुरारब्धयुद्धा देवोपेतैर्भवदनुचरैः संगता भङ्गमापन् कालात्मायं वसति पुरतो यद्वशात् प्राग्जिताः स्मः किं वो युद्धैरिति बलिगिरा तेऽथ पातालमापुः तावद्दैत्यास्वनुमतिमृते भर्तुरारब्धयुद्धाः देवोपेतैर्भवदनुचरैः संगता भङ्गमापन्
कालात्मायं वसति पुरतो यद्वशात् प्राग्जिताः स्मः किं वो युद्धैरिति बलिगिरा तेऽथ पातालमापुः